संदेशं सम्यक् देशं संदेशं श्रीगुण्डिचा मण्डपं त्वं गच्छ तत्र शिखरिषु नीलाद्रौ 22 सोपानतया कृतेषु पदन्यासं कृत्वा गच्छ। श्रीमन्दिरे अन्न अपुपादि विविध प्रसादाः आसन्। तद्विना महानदी प्रभृतीनां पवित्रजलेन सम्मानितं भक्तैः निवेदितं च प्रपानकादि उपभुज्य त्वं गन्तासि। रथयात्रा समये आकाशे ऐन्द्रं धनुः दृष्ट्वा महाकवेः कालिदासस्य भावना गोपवेशस्य विष्णुः इति उत्प्रेक्ष्य चमत्कारं जनयति। तत्र श्रीक्षेत्रे बडदाण्डे बळगण्डी इति स्थाने विश्राममण्डपस्य भावना एवं विश्राममण्डपस्य परिकल्पना अपि कृता वर्तते। पूर्वं तत्रैव बळगण्डी पर्वतः आसीत् इति श्रूयते। तत्रैव श्रीजगन्नाथः श्रीगुण्डिचा यात्रायां गमनसमये विश्रामग्रहणं कुर्यात्। तत्र बळगण्डी निकटे पूर्वं नदीप्रवाहः आसीत् इति कारणेन षड्रथानां व्यवस्था परिकल्पिता। श्रीमन्दिरतः बळगण्डी पर्यन्तं 3 रथेषु देवाः आनीयन्ते स्म। ततः नौकया नदीतरणं कारयित्वा अपरपार्श्वतः पुनः रथत्रयेण गुण्डिचामन्दिरं प्रति रथयात्राविधानपरम्परा परिपाल्यते स्म। इदानीं तु तत्रैव सेतुः निर्मितः, स च बडशङ्खरूपेण ज्ञायते। टीकाकारः एतद् मनसि निधाय बळगण्डी समीपस्थाम् अष्टदिक्प्रणालीमपि वर्णयति। श्रीगुण्डिचा यात्रा समये बडदाण्डे विविध वस्तूनां क्रय विक्रयेण श्री समृद्धेः अपूर्वा शोभा अपि श्लोके महाकविना निबद्धा वर्तते। हारान् तारान् स्तरलगुटिकान् कोटिशः शङ्खसूक्तिः सस्पश्यामान् भरकतमणिन् उन्मयूखप्ररोहान् दृष्ट्वा यस्यां विपणिरचितान् विद्रुमाणां च भङ्गान् संलक्ष्यन्ते सलिलनिधय स्तोयमात्रावशेषाः। तत्र गुण्डिचामण्डपे विविधानाम् उत्सवानामपि वर्णनं दृश्यते। एवमेव तत्र तस्मिन् काव्ये कथं महाप्रभोः श्रीजगन्नाथस्य रथयात्रायाः वर्णनास्ति इति अद्भुतरीत्या वर्णयति कविः। एवं च कथितं पथि श्मशाने गृहमण्डपे वा रथ्याप्रदेशे भुवि यत्र तत्र इच्छन् अनिच्छन् पुरुषोत्तमाख्ये देहावसाने लभते च मुख्यम् इति इन्द्रद्युम्नं प्रति श्रीजगन्नाथः कथयति। तत्र अवश्यं मुख्यप्राप्तिर्भवति इति टीकाकारस्य अभिप्रायः। एवमेव टीकाकारः 17 श्लोकी व्याख्यानं प्रस्तौति। पूर्वम् अष्टाङ्गयोग एव मुख्यसाधनमिति प्रतिपाद्य श्रीजगन्नाथः स्वमुखेन भक्तचूडामणिम् इन्द्रद्युम्नं भक्तवात्सल्येन चतुर्धामूर्ति उपासनरूपं जोगचूडामणिं कथयति इति टीकाकारः अभिप्रैति। अतः वयं पश्यामः तत्र तत्र भक्तियोगस्य स्वरूपं सुभद्रास्तुतिः, बलभद्रस्तुतिः, सुदर्शनस्तुतिः एताः स्तुतयः तत्र सन्ति इति टीकाकारस्य अभिप्रायः वर्तते। अतः अद्य एतस्य नूतनस्य तथ्यस्य उपस्थापनाय मम इच्छा संजाता वर्तते। अन्ते च कथयति कविः इन्द्रद्युम्नमुखेन श्रीजगन्नाथं प्रति स्वीयं भक्तिभावं निवेदयति। एतत् कृत्वा प्रियसमुचित प्रार्थनं चेतसो मे स्नेहार्द्रात्मा विधुर इति वा मयि अनुक्रोश बुद्ध्या इष्टान् देशान् विचर जलद प्रावृषा संभृत श्रीर्मा भूदेवं क्षणमपि च ते विद्युता विप्रयोगः। ब्रह्मपुत्रस्य टीकाकारः कथयति, हे प्रिय अंतरात्मतया परम प्रेमास्पद श्री जगन्नाथदेव त्वं मम चेतसः समुचितं योग्यं प्रार्थनं एतत् प्रागुक्तं सर्वं कृत्वा सौहार्दाद् वा मयि अस्य शोभनं हृदयं दृढा भक्तिरिति हेतुर्वा अथवा मम एतादृशी भक्तिः कुतः अयं विधुरः संसारानलसन्तप्तः एनम् उद्धरिष्यामि मयि अनुक्रोशबुद्ध्या वा जलदानं मेघानां सम्बन्धिन्यां प्रावृषा वर्षाभिः संवृता श्रीयस्य एवं भूतस्य इष्टान् अभिलषितान् देशान् गुण्डिचा परिसरान् विचर तत्रैव भ्रमणं कुरु तव एवं अनेन प्रकारेण विद्युतार्थात् विद्योतते अनेन नीलाद्रिसिंहासन विजयशोभया क्षणमपि विप्रयोगो विच्छेदमाभूत् नीलाद्रिसिंहासनात् तव विच्छेदः माभूत् इति अद्भुतरीत्या तत्र महाप्रभो जगन्नाथस्य रथयात्रां तत्र वर्णयति। एवमेव ये संस्कृतकवयः भवन्ति तेपि महाप्रभोः जगन्नाथस्य तत्र वैशिष्ट्यं प्रकटयन्ति। मुकुन्दमालायां कविः विविध धर्ममार्गानुगमनशीलेभ्यः भक्तेभ्यः साधारणजनेभ्यश्च स्वकीय भेदभावनां परिहाय सामाजिक श्रृंखला रक्षार्थम उद्घोषयति। कथयति, भो भो वैष्णव शैव शक्त परमोदारा परार्था प्रिया भिक्षु प्रार्थयते रघुत्तमयिमां भिक्षां सतां शर्मतां निर्भेदे परमेश्वरे हरिहर श्री कालिकाद्या हृदये भेदेच्छां परिमुच्य मुञ्चतसा स्व नारकीयातनाः। कविः श्री जगन्नाथरथोत्सव काव्ये अपि एवमेव कथयति, सर्वेषां
सर्वामेव समृद्धिमत्र महतिम् आध्यात्मिकीं पार्थिवीं सत्शिक्षां च शरीररक्षणपरां दीक्षां प्रशान्तां मतिम् आनेतुं सकलां जबेन च करिष्यामो व्यवस्थां यथा तामासिर्नवशक्ति भक्ति परमो साहं प्रयच्छ प्रभो। महाप्रभो पुरतः प्रथानां पुरतः भक्तः प्रार्थनां करोति। सर्वे भक्ताः इदानीं प्रार्थनां कुर्वन्ति। कवि तदेव लिखति रथयात्रा समये देशस्य राष्ट्रस्य सर्वेषां मनुष्याणां सकलस्य मानवसमाजस्य कथं तत्र हितं भवतु इति कवि कथयति। देशात् नः सठता अनृतं कपटता विश्वासघातं महत् चौर्यं लोलुपता च रोगनिकरो दूरं द्रुतं गच्छतु मालात्मं बहुहृतं परधनं कष्टार्जितं यत् क्षणात् क्रेतु सन्निकटात् नयन्तु वणिजो लोभात् कदा जीवने। एवमेव श्रीक्षेत्रे श्रीनीलाद्रिशस्य संस्कृतौ पुरुषार्थसाधनस्य महत्त्वं प्रकटीक्रियते। वयं पश्यामः तत्र नन्दिघोषरथस्य अपूर्वं सौन्दर्यं। बडदाण्डे नन्दिघोषरथः तत्र इदानीं स्थिरतया वर्तते। वयं तत्र अवलोकयामः रथस्य सौन्दर्यं। तत्र विविधैः महोत्सवैः साधारणजनतानां कृते धर्म अर्थ काम मोक्षरूपाणां पुरुषार्थचतुष्टयानां सम्प्राप्त्यर्थं प्रेरणा प्रदीयते। तत्र विविधयात्राभिः जाति धर्म वर्ण विद्वेषभावानां प्रशमनपूर्वकं यथा शान्तिप्रतिष्ठायै प्रयत्नः क्रियते न तथा अन्यत्र इति वक्तुं शक्नुमः। श्रीनीलाद्रिशस्य जगदीश्वरस्य महाप्रभो श्रीजगन्नाथस्य या संस्कृतिः विश्ववासिनां कृते न्यायमार्गेण जीवनं यापयितुं प्रेरयति। विश्वसंस्कृतिषु विद्यमानानां धर्म दर्शन सामाजिकता प्रभृतीनां प्रमुखतथ्यानां मानवतावादेन सह यः सुसम्पर्कः स च श्रीक्षेत्रसंस्कृतौ समन्वितो दृश्यते। मानववादस्य प्रतिफलनमत्र प्रतिशत्रं परिलक्ष्यते। हिंदू धर्म भावनायां सर्वे देवाः कमनीयाः भवन्ति, परन्तु श्रीनीलाद्रिशः कश्चित् व्यतिक्रमः। तन्मूर्तेः पर्यालोचनेन सः कदाकारः अर्धनिर्मितः असम्पूर्णश्च दृश्यते, परन्तु अपूर्णतायां परिपूर्णता तत्र प्रतीयते। वैदिकमन्त्रः ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते इति परिपूर्णस्वरूपः श्रीनीलाद्रिनाथः श्रीनीलाद्रिशः श्रीजगन्नाथः महाप्रभुः। श्रीनीलाद्रिशस्य संस्कृतौ परिवारवादस्य चित्रमपि प्रतिफलितमस्ति। श्रीरत्नसिंहासने चतुर्धा मूर्तीनां संस्थापना महतः परिवारवादस्य भ्रातृभगिनीभ्यां सह रथयात्रावसरे विश्ववासिनां कृते परिवारवादस्य समाजवादस्य विश्वसंस्कृतेश्च महनीयतां समुद्घोषयति इति कविपण्डिताः सहर्षम् उद्घोषयन्ति। तत्र श्रीनीलाद्रिशस्य संस्कृतेः पर्यालोचनेन भारतस्य राजनीतौ अर्थनीतौ स्वास्थ्यसेवायां कलादिक्षेत्रेषु च प्रभावः तत्तत् समयानुसारं परिलक्ष्यते। श्रीजगन्नाथचेतनायाः प्रभावात् प्राचीन उत्कलस्य राजनीतिकं चित्रं सर्वथा प्रभावितम् आसीदिति इतिहासात् ज्ञायते। एवमेव वयं संक्षेपतः यदि आलोचयामः तर्हि श्रीक्षेत्रस्य सांस्कृतिकं महत्त्वं श्रीनीलाद्रिशस्य सांस्कृतिकं वैभवं च विश्वसंस्कृतिं सर्वथा प्रेरयति इति। अतः अस्माकं कृते रथयात्रा सत्शिक्षां ददाति। एवं समाजे शान्तिः समाजे मैत्री समाजे प्रीतिः समाजे भ्रातृभावः प्रतिष्ठितो भवतु इति रथयात्रायाः प्रमुखं लक्ष्यं भवति। अतः ये भवन्ति अस्माकं कवयः ते सर्वथा प्रार्थनां कुर्वन्ति। सुप्रभातस्तोत्रे कवि कथयति श्रीसस्वधाम सुखधाम विहाय दिव्यम् उद्धर्तुमार्तजनतां भववारिरासे स्वस्राग्रजेन च समं त्वमवातरः क्षिमां श्रीनीलपर्वतपते तव सुप्रभातम्। प्रोफेसर गौरीकुमार ब्रह्मा महोदय एवं लिखितवान् अनुच्च नीलभूधरे समुच्च रम्य मन्दिरे विराजते हि चत्वरे जगत्पतिर्विशुद्धये अनाथ नाथ इत्ययं वदन्ति मानवा भयं विहाय तस्य चाश्रयं नयन्ति मुक्तिसिद्धये। एवं कवि लिखति विश्वं विधीशेन्द्रकरे निधाय सस्वन्निवृत्तप्यवितुं स्तुतस्तैः अश्वाननादिर्भवति हयस्तं विश्वं जगन्नाथमहं प्रपद्ये। एकः कविः सः कथयति प्रार्थनां करोति कान्तिं सुरेत्रककुभः परिवीक्ष्य रक्तां काकादिकाकुरचितं भयमातनोति काकास्थितिर्भवति कश्चन वेत्ति कश्चित् नीलाद्रिनाथचरणौ शरणं प्रपद्ये स्वर्गतः शर्मा प्रार्थनां करोति। रथयात्रा समये वयं जगन्नाथस्य कृते प्रार्थनां कुर्मः। एवं कथयामः अस्माकं राष्ट्रे कोरोना संकटकाले सर्वे जनाः सुखिनः भवन्तु, सर्वे जनाः भयमुक्ताः भवन्तु, सर्वत्र संसारात् भयं दूरीभूतं भवतु, अस्माकं तत्र दुर्भावनाः
अवश्यं दूरीभूताः भवन्तु। अतः प्रमोदचन्द्रमिश्रमहोदयः लिखति दुर्भावना मम सदा हृदि सम्प्रविश्य दुष्कर्म साधन विधौ तनु चोदयन्ति दुर्वापरा धनचयैर्हृदयं विषण्णं श्रीमन्दिरे मम देहि करावलम्बम्। एवमेव तत्र श्रीजगन्नाथ सुप्रभातस्तोत्र मंजरी मध्ये कविः कथयति ब्रह्मेन्द्र देवगणवन्दित पादपद्म श्रीश प्रभो गिरीशमित्र सरोजनेत्र नीलाभ्रगात्र सुचरित्र पवित्र मूर्ते नीलाचले मम देहि करावलम्बम् नीलाचले मम देहि करावलम्बम्। अन्ते भगवत् जगद्गुरुः शङ्कराचार्यस्य या स्तुतिः वर्तते तामेव स्तुतिं समर्पयामि भवतां कृते। हरः त्वं संसारं द्रुततरमसारं सुरपते हरः त्वं पापानां विततिमपरां यादवपते अहो दीने नाथे निहितचरण निश्चितपदं जगन्नाथ स्वामी नयनपथगामी भवतु मे। भुवनेश्वर दूरदर्शन केन्द्र पक्षतः एवं च प्रसार भारती पक्षतः तथा ओडिशा सर्वकारस्य ओडिशा प्रशासन पक्षतः अत्र संस्कृत भाषया धारा विवरणी प्रदानाय यः अवसरः प्रदत्तः तदर्थं सर्वेषां तत्र अधिकारिणां कृते वयं हार्दं कार्तज्ञं विनिवेदयामः। देवभाषया संस्कृतभाषया महाप्रभो श्रीजगन्नाथस्य रथयात्रायाः यत् प्रसारणं जातम् अनेन जगति अवश्यं मङ्गलं भविष्यति जगति अवश्यं कल्याणं भविष्यति एवं च सर्वे अवश्यं स्वस्थाः भविष्यन्ति कोरोना रोगात् वयं विमुक्ताः भविष्यामः कोरोना सङ्कटः दूरीभूतः भविष्यति इति महाप्रभोः चरणकमलतले वयमद्य पवित्रदिने शुभदिने सविनयं विनिवेदयामः। इदानीम् अत्र धाराविवरणीम् अग्रे सारयितुम् अहं तत्र निवेदयामि महोदयम्। Jai Jagannath, all the glories to Lord Jagannath. Now in Kapil Samhita it is written Sarvesang Chaiva Sarvadevanang Raja Sri Purushottamam Sarvesang Chaiva Sarvakhetranang Raja Sri Purushottamam. This means that Lord Jagannath is Lord of the universe and the abode of Lord Jagannath is the king of all abodes. So royalty and dignity, they are all added to the Jagannatha consciousness because that is the way the devotee thinks about the entire consciousness. Now there is a popular belief among the devotees eyeing on the salvation to get himself or herself free from the bondage of punarjanma na vidyate. It is believed that if in this swing, when he attains the name of Govinda, or when he is on the cruise attaining the name of Madhusudana, or even the black dwarf, when he is there, when he adorns the chariot of Nandighosa, just one view of the large eyes, or even one view of the presence of the Lord, or even a consciousness, a self-realization about the presence of divinity, that is enough to break the bondage of rebirth, and that is the way one can set its soul free from all these bondages in attaining the salvation or the mukhya. Salvation or mukhya comes to the blessed who have the faith and love and has a glimpse of the Lord on the chariot. That is what is believed, and that is why people from far off and people from all walks of life, they make a beeline here on the Grand Road, or to have the darshan of the Lords or the deities in the Gundicha temple. It is believed that one darshan in Gundicha temple just once in a time, that is more than thousands of darshans or paying obeisance in the main temple called Sri Mandir. So that is why it is there, the belief is there. It must be having some religious significance. Of course, it is the belief and trust. And everything becomes subsidiary in front of the trust and the belief. But this year, like the previous year, has been a deviation that everybody has spoken about it in enough of way. And also everybody has come to understand because of the pandemic. Hopefully, in the coming years, maybe from the next year onwards, there will be no such pandemic, and the world will no longer reel under the threat and the fear of the danger. And there will be the love, and there will be the peace. There will be
reigning once again on this earth and on this abode of Lord Jagannatha. And Lord Jagannatha has a cross-cultural appeal. He belongs to all people, he belongs to all ages, he belongs to all times also. There is little else elsewhere to compare with the splendor and the popularity that makes it eternally blissful and present an experience for the religious seekers. And the fame of Lord Jagannatha temple at Puri throughout the world is to a large extent due to this car festival. The history of the car festival of Lord Jagannatha, like the history of the cult of Lord Jagannatha, is shrouded in obscurity and in mystery. Everything is a mystery that is connected to Lord Jagannatha. No one can claim that he has come to understand all the details about the practice and worship of Lord Jagannatha. Everything is mystery, everything is shrouded, and only when one looks at it from one vantage point, only gets to see only half of it. And that is why Lord is construed as the Lord of day and the Lord of night also. So when one stands in the day, only gets to find the light, and when one moves in the night, one gets to find the darkness. So at one time one cannot have the light and darkness simultaneously, and that is the way one cannot have the entire understanding of the Jagannatha consciousness, because he pervades all time, all space and all places also. And this is the way the chariot of Lord Jagannatha travels on the quietude of the grand road, and in the front of a Nandi horse there is the four strings of devotees, particularly the servitors, the ritualists and the functionaries. They are lined in four lines, and all around them there is a cordon, and there is a signal that coming from the Devadalana chariot that belongs to Goddess Shubhadra. It is nearing the point of Gundicha temple, Lions Gate. There is another Lions Gate in front of the Gundicha temple. There are two entrances, main entrances to the Gundicha temple. One is called the Lions Gate entrance, and this is on the western side, and on the eastern side there is the entrance that is called the Nakachana Dwara. It has a special history because the queen of the Gajapati king, he gave away the nose ring, and raising money from that, as it is believed by many people, she constructed another passage to main passage to the temple. So entry is done through one way, that is the Lions Gate, and when the deities they get into the temple on the Pahandi, they go through that way, and when they make an exit just to alight the chariots on the return journey, they come out of the precincts of the temple through that Nakachana Dwara, or the gates of Nakachana. But almost they're all the same thing, constructed in the Odissan style of architecture. It's a combination of Pidha Deula and the canopy structure. So this is the chariot of Lord Jagannatha, very aptly painted yellow and also draped in yellow, and very superbly yoked on the forefront of the chariot are the white horses. Everything has a name, and there is a bigger crowd all around the chariot here, because everybody wants to have a view of Lord Jagannatha, and nobody gets satisfaction, complete satisfaction, total satisfaction just after viewing Lord Jagannatha. The more you see the big two eyes, the more you crave to see. That is the insatiable devotion in the people, and this is how it is happening. And it is now stopped for a moment. Maybe there is a little bit of problem in the maneuvering because so many people are around it, and there are the voice sevakas, voice servitors there who are perched on the ground floor of the chariot structure, and there is the signal, and anytime it could begin with the rolling. Yes, it has started rolling, and with the sing-song moment of the Dahuka, who usually sings
the lyrics, not mostly bird lyrics, but also lyrics patterned on the Puri dialect. Of course, a lot of humor is there, and lot of things to be learnt, and pieces of wisdom, the specks of wisdom, or the gems of wisdom that is sprinkles through the lyrics. That is also very essential, because that instills in the people a greater amount of motivation. Motivation is all important here. Look at the huge size of the deities, the figures, how they are carried from the inner part of the temple down the 22 steps onto the grand road, and then to be alighted to the chariot. So it's not a simple task, it's a stupendous task. And for that you don't require a muscular body or a hefty body, but also you need total surrender to Lord Jagannatha. We have seen enough of times, history has also recorded, we have also seen in Madhula Panji or the Brahma Chronicle, that there are times when Lord didn't like to move an inch also. So that is the way. He played hide and seek with the servitors and with the devotees there. And when there was one time, I remember it happened in 1960s when the father of the present Gajpati king, late Gajpati Maharaja Bir Kishore Dev was there, who was a great athlete, great football player, a great sportsman. So when he was there in the seat of Gajpati, there it so happened that in Pahandi there happened some disturbance, and there was a rift between the Daitaj, and the Lord could not be carried, and time was running out, and that is the time Gajpati king called his friends, and they moved there to the 22 steps to carry the Lords. And looking at the spirit of the Gajpati Maharaja himself, putting on the loin cloth and getting ready to lend the shoulders along with his friends, that is a time that brought a great motivation to the Daitaj, and they all came together, forgetting the differences, and they became one. And this is in fact the symbolism that is presented through Jagannatha consciousness. There is no difference. We always live in unison, and there is a peaceful coexistence, and that was exerted there. And the Lords, they had a comfortable Pahandi to be alighted to the chariots. Now this is one occasion, and a second occasion I must take it as an anecdote from the time of the present Gajpati Maharaja. Decades back, there was a problem, and the Lord could not move. And of course there was no difference among the Daitas or the non-Brahmin servitors or the ritualists. But they were all in unison, and they tried their best to lift the Lord, but the Lord didn't move an inch, and that was enough of a tremor that was exerted into their minds, and everybody became nervous. What has happened? Why we are not able to lift the Lord? And the message was sent to the Gajpati Maharaja. And the message was sent to the Gajpati Maharaja, and the present Gajpati Maharaja, forgetting everything, without the regality, without the adornment, he started running towards the 22 steps. And that is the place. When he reached there, he just laid prostrate before the Lord Jagannatha. And there he made an appeal. What is this? What is this mystery? Why are you playing with us? Why can't you allow us to do the service in the proper way? And that exactly happened in such a way. And after paying the obeisons, the Lord gave blessings to the Gajpati Maharaja, and immediately after that, in his presence, the Daitaj, they were able to lift the Lord. That happened. So that is the way. It is the question of surrender, devotion, love, trust and belief. These are the essence of Jagannatha consciousness. And without them, the rituals, they have no meaning. And to carry on further, it's over to Professor Acharya to carry in Sanskrit. जयतात् जगन्नाथः पवित्र रथयात्रा दिवसे महाप्रभोः श्रीजगन्नाथस्य विविध यात्राणां विषये अस्माभिः चर्चा कृता। श्रीमन्दिरस्य शक्तिलिपि अनुसारं न केवलम् अत्र 12 यात्राः भवन्ति, प्रायः तत्र 59 संख्यकाः 59
एकोनषष्टिसङ्ख्याकाः यात्राः अपि तत्र भवितुम् अर्हन्ति इति सूची वर्तते। एवमेव कवेः नरसिंहदासस्य अभिनव जगन्नाथप्रस्ताव इति ग्रन्थे तत्र प्रमुख द्वादशयात्राणां विषये सूचना प्राप्यते। आषाढे गुण्डिचा यात्रा, श्रावणे कुञ्जमन्दिरं, जन्माष्टमी भाद्रपदे मासि चास्मिन् संयके, विजयादशमी चैव ऊर्जेरासोत्सवस्तथा तदुत्सवे परैः प्रातः कर्तव्या गोष्ठीमार्जनी, मकरे नवसङ्ख्यैव भ्रामयित्वा जनार्दनं, दोलयात्रा तपस्ये च तदङ्गे दधिखेलनं, रुक्मिणीद्वाहनं चैत्रे वैशाखे चन्दनोत्सवः, ज्येष्ठे स्नानं रमेशस्य यात्रा द्वादशसङ्ख्याकाः। तत्र वस्तुतः दोलयात्रा एव प्रमुखा यात्रा भवति। यात्रा इयं तत्र फाल्गुनयात्रा इत्यपि कथ्यते। फाल्गुनमासस्य दशमी तिथिम् आरभ्य पौर्णमासीपर्यन्तम् इयं यात्रा परिपाल्यते। तदुक्तं दशमी दिनमारभ्य यावत् पञ्चदशी भवेत्, फाल्गुनस्य शीते पक्षे फाल्गुयात्रा हरेर्भवेत्। फाल्गुनमासस्य शुक्लपक्ष दशमी तिथितः पौर्णमासीपर्यन्तं दोलयात्रा विधीयते। तत्र दशमीतः चतुर्दशमी यावत् प्रतिदिनं महाप्रभोः सन्ध्याधूपात् अनन्तरम् उत्सवमूर्तयः यथा मदनमोहनः, लक्ष्मीः, सरस्वती च तथा लोकनाथः, यमेश्वरः, मार्कण्डेश्वरः, नीलकण्ठः, कपालमोचनश्चेति पञ्चमहादेवैः सह श्रीजगन्नाथवल्लभमठं प्रति समायान्ति। तत्र चतुर्दश्यां रात्रौ वह्न्युत्सवः परिपाल्यते। पूर्णिमायां तिथौ लक्ष्मी सरस्वतीभ्यां सह श्रीदोलगोविन्दः श्रीजगन्नाथमन्दिरस्य उत्तरस्यां दिशि विद्यमाने दोलमण्डपे 21 वारं परिक्रम्य विराजते। तत्र दोलमण्डपे दोलास्थितदेवदर्शने संसारबन्धनात् मुक्तिर्लभ्यते इति लोकप्रसिद्धिः वर्तते। यः पश्यति जगद्धाम दोलायां परमेश्वरं, न स गर्भगृहं याति यावत् आचन्द्रतारकं। तत्र भविष्योत्तरे उल्लिखितमस्ति यत् फाल्गुने पौर्णमास्यां तु विदध्यात् वैष्णवैः सह श्रीकृष्णप्रियभक्तस्य वसन्तस्यार्चनोत्सवं, य एवं कुरुते पार्थ शास्त्रोक्तं फल्गुनोत्सवं, तत्प्रसादार्थसिद्धिश्च तस्य सर्वे मनोरथाः। एवमेव ब्रह्मवैवर्ते प्रतिपाद्यते। एकादशी तृतीया च पौर्णमासी त्रयोदशी पूर्वविद्धा तु कर्तव्या यदि न स्यात् परे अहनी, चेश्चेत् पौर्णमी राजन् फाल्गुने च यदा भवेत् तद्दिने च प्रकुर्वीत दोलयात्रा महोत्सवम्। नीलाद्रिमहोदय ग्रन्थे 34 अध्याये दोलयात्रावर्णनं दृश्यते। तत्र ब्रह्ममुखेन त्रयः प्रार्थनाश्लोकाः प्रदत्ताः सन्ति। ध्यायेत् केलि कदम्बमूलनिलयं वृन्दावने शोभने, नानापुष्पलतावितान मधुरे चञ्चत् पिकालीश्वरे, कालिन्दी जलशीकराञ्चितमरुत् संसेव्यमाने वने, क्रीडन्तं नवमञ्जुगोपरमणिजुष्टं सरुष्टान्तिकं, नीलेन्दीवरसुन्दरं सुनयनं चन्द्राननं पावनं, बन्धुकाधरसन्मितम् अपरिलसदु बाष्पावलीवेष्टितं, चञ्चच्चक्रगदाब्जशङ्खविलसदु भास्तारविन्दं लसदु, वेणुं पीततरां सुखं सुमधुरं दोलायमानं परं, पद्माक्मा सहितं सुवर्णमुकुटं प्रद्योतमानं सुरैः, गन्धर्वैर्मुनिपुङ्गवैः सरभसं प्रस्तूयमानं सदा, राजद्गोरजसंचितं दिनमणि व्यूहप्रभाभास्वरं, कंदर्पार्बुदसुन्दरं सुचतुरं गोविन्दमानन्ददम् इति दोलायात्रा। अनन्तरं दमनकयात्रा। दमनकमिति प्रान्तीयभाषया दयणा इति उच्यते। इयमेकः मालाविशेषः। एवमेव नानाविधमणिमुक्तापुष्पादयः कृतिताः भवन्ति। मणि विद्रुम मालाभिर्मन्दार कुमुदादिभिः इयं सांबसरी पूजा तवास्तु गरुडध्वज। दमनकमिति पत्रविशेषः सुगन्धिः इति उच्यते। विशेषतः तैः पत्रैः निर्मिता माला दमनकमाला इति कथ्यते। अस्याः दमनकमालायाः श्रीनीलाद्रिशस्य विजयप्रतिमायाम् अर्पणार्थं विशिष्टः कश्चन सांवत्सरिक उत्सवः श्रीमन्दिरे चैत्रमास शुक्लपक्ष चतुर्दशी तिथौ परिपाल्यते। इयमेव यात्रा दमनकयात्रा नाम्ना प्रसिद्धा अस्ति। अतः यात्रा भागवते कथ्यते। चैत्रे मासी शीते पक्षे चतुर्दश्यां विशेषतः श्रीकृष्णस्य च प्रीत्यर्थं कार्यं दमनकार्पणम्। तन्निर्णयमपि स्कन्दपुराणे वर्तते। चतुर्दशी च कर्तव्या त्रयोदश्यायुता सदा भगवतपरितोषार्थं कार्यं दमनकार्पणम्। मालाया अर्पणार्थं प्रार्थनाविधेः अपि उल्लेखः दृश्यते। एवं प्रार्थना क्रियते भगवतः कृते। देव देव जगन्नाथ वाञ्छार्थस्य प्रदायक
हृत्स्थानं पुरय देव कामान् कामेश्वरी प्रिय इदं दमनकं देव गृहाण मदनुग्रहात् इमां सांबसरीं पूजां भगवन् परिपूरय रोग शोक ताप पापेभ्यः मुक्त्यर्थं दमनकधारणस्य सेवनस्य च निर्देशः वर्तते एतद् दमनकं ये वै खादन्ति च वहन्ति च सर्वपापविनिर्मुक्ता तथा रोगैः प्रमुच्यते दयना इति अत्र स्थानीयभाषायाम् उच्यते श्रीजगन्नाथस्य दयनाभूषणं मानसे प्रकल्प्य भक्तकविः सालवेगः अपि ओडियाभाषया प्रार्थनां कृतवान् आहे नीलगिरि कुम्भ श्रीभुजे दयना केरि केरि इति प्रार्थना अपि अत्र प्रसिद्धा वर्तते एवमेव अक्षयतृतीया वर्तते यात्रा इयं चन्दनयात्रा नाम्ना प्रसिद्धा अस्ति वैशाखमासस्य तृतीयातिथेः प्रारभ्य ज्येष्ठकृष्णाष्टमीं यावत् 21 दिनानि यावत् इयं यात्रा अनुष्ठीयते तदुक्तं लीलाद्रिमहोदये वैशाखस्य शीते पक्षे तृतीयाक्षसंज्ञिका तत्र मां लेपयेत् गन्धलेपनैरतिशोभनं वैशाखे च शीते पक्षे तृतीयायां जगद्गुरोः नौकाक्रीडां प्रकुर्वीत सर्वकामार्थसिद्धये उत्सवे अस्मिन् श्रीजगन्नाथस्य विजयप्रतिमा उत्सवमूर्ति मदनमोहन श्रीलक्ष्मी सत्यभामाभ्यां सह प्रतिदिनं विमान आरोहणपूर्वकं श्रीमन्दिरात् नरेन्द्रपुष्करिणीं प्रति समानीयते विजयोत्सवेऽस्मिन् श्रीलोकनाथः यमेश्वरः कपालमोचनः मार्कण्डेश्वरः नीलकण्ठेश्वरः इति पञ्च महादेवानां विग्रहाः अपि आनीयन्ते इति वयं तद् जानीमः अत्र अनन्तरं स्नानयात्रा भवति ज्येष्ठमासस्य पूर्णिमायां तिथौ श्रीलीलाद्रिशस्य स्नानयात्रा परिपाल्यते तदुक्तं ज्येष्ठे मासि शीते पक्षे पौर्णम्यां जगदीश्वरं स्नापयेत् तीर्थतो येन सर्वमङ्गलसिद्धये उत्सवे अस्मिन् श्रीजगन्नाथमन्दिरे विद्यमानायां स्नानवेदिकायां चतुर्धा मूर्तिं संस्थाप्य अष्टोत्तरशतकुम्भजलेन सेवकैः स्नानं विधीयते अतः नीलाद्रिमहोदये कथ्यते स्वयंभुवकृते तत्र दर्शेतव मखाञ्चिते अवतीर्ण स्वयं ज्येष्ठ्यां तत्र जन्मदिनं मम भगवतः श्रीजगन्नाथस्य जन्मदिनं भवति स्नानपूर्णमीति तत् पौर्णमासी दिने भूप स्नानं मे कार्यमादरात् महास्नानविधौ भक्त्या यथाविधि महोत्सवैः एवमेव देवस्नाननिमित्तं तिथिः स्मृतिशास्त्रेऽपि निरूपिता वर्तते अतः स्नानयात्रा सूर्योदयादेव परिपाल्यते इति तत्र वर्तते एवमेव रथयात्राविषये अद्य आदिनं वयं चर्चां कृतवन्तः रथयात्रायाः वैशिष्ट्यं हिन्दीभाषया आङ्ग्लभाषया संस्कृतभाषया वयमत्र चर्चां कृतवन्तः एवमेव शयनयात्रापि प्रसिद्धा वर्तते आषाढमासस्य शुक्लपक्ष एकादशी तिथौ भगवतः शयनयात्रा विधीयते जगतः मङ्गलनिमित्तं भगवान् विष्णुः अस्यां तिथौ रात्रौ शयनं करोति इति यात्रा भागवते उच्यते आषाढे शुक्लपक्षे तु चैकादश्यां विशेषतः निशायां च स्वपेद विष्णुर्जगन्मङ्गलहेतवे जगतः मङ्गलाय भगवान् विष्णुः शयनं करोति वामदेवसंहितायां श्रीवामदेवमुखेन उच्यते शृणोतु भद्रे जगदीशितुश्च यथा भवेद्वा शयनस्य यात्रा आषाढमासे हरिवासरेतां शीते च पक्ष्ये कृतवान् नरेन्द्रः यदा समाप्ता च तृतीयपूजा याचार्यवर्याश्च तदा विशन्ति रक्षन्ति तेऽपि प्रभुसन्निधौ च तादेवतास्तु क्रमतस्तु देवी एवमेव लीलाद्रिमहोदये अस्याः यात्रायाः सविस्तरं वर्णनं लभ्यते अत्र यात्रा इयं सायिनी यात्रा इत्यपि उल्लिखितं वर्तते एवमेव अयनविधौ दक्षिणायनयात्रापि प्रसिद्धा वर्तते यात्रा इयं कर्कटसङ्क्रान्तौ अनुष्ठीयते एतद्दिने सङ्क्रमणस्य पूर्ववर्तिनि 20 दण्डात्मिके पुण्यकाले भगवतः श्रीजगन्नाथस्य 16 उपचारविधिना पूजनम् अनुष्ठाय क्षयत कल्मष भूत्वा जनः विष्णुपुरं व्रजति इति पुरुषोत्तमक्षेत्रमाहात्म्ये वर्णितं वर्तते अतः परं प्रवक्ष्यामि दक्षिणायनमुत्तमं सङ्क्रान्तेः पूर्वकाले या कला वैंशतिर्मता अयने दक्षिणे तस्मिन् अर्च्यमानं श्रियः पतिं विहाय सर्वपापानि विष्णुलोकं व्रजन्ति ते यात्रा भागवत वचनानुसारं कर्कट संक्रमणात् पूर्वं 20 घटिका पुण्यकालो भवति इति एवमेव वामदेवसंहितायाम् अस्या यात्रायाः अपि महत्त्वं कथ्यते एतस्मिन् समये देवी ये पश्यन्ति जनार्दनं सुखानि प्राप्नुवन्ति चान्ते वैकुण्ठमाप्नुयुः एवमेव अग्रे अयनविधौ उत्तरायणयात्रा मकरसङ्क्रान्तियात्रा अपि विधीयते इयं यात्रा मकरसङ्क्रान्तियात्रा इति प्रसिद्धा मकरसङ्क्रमणस्य परवर्तिनि 20 दण्डात्मिके पुण्यकाले श्रीजगन्नाथस्य दर्शनमात्रेण सकलानि पापानि क्षीयन्ते इति ब्रह्मपुराणे कथ्यते एवमेव तत्र उत्तरे दक्षिणे विप्रास्त्वयने पुरुषोत्तमं दृष्ट्वा रामं च कृष्णं च भद्रां भद्रप्रदायिनीं त्यक्त्वा सर्वाणि पापानि विष्णुलोकं स गच्छति
अन्ते तत्र पार्श्वपरिवर्तनयात्रापि अस्ति इति वयं किञ्चित् आलोचयामः। भाद्र शुक्ल एकादश्याम् इयं यात्रा अनुष्ठीयते। अतः स्कन्दपुराणे कथ्यते अतः परं प्रवक्ष्यामि पार्श्वस्य परिवर्तनं साहितस्य जगद्भर्तुः परिवर्तयितुर्युगं नभस्ये विमले पक्ष्ये सम्प्राप्ते हरिवासरे संध्याकाले तदा विप्रा कर्म कुर्युर्यथा विधि। एवमेव देवोत्थापन यात्रापि प्रसिद्धा वर्तते। यात्रा इयं शयनपरिवृत्ति यात्रा इति प्रसिद्धा। कार्तिक शुक्ल एकादश्यां श्रीजगन्नाथ शयनात् उत्थितो भवति इति यात्रा इयं देवोत्थापन यात्रा इति उच्यते। अतः यात्रा भागवतग्रन्थे उच्यते कार्तिके शुक्लपक्षे च देवस्य सारङ्गिणः उत्थापनं विधिं चैव निशायां च समाचरेत्। एवमेव प्रावरणषष्ठी यात्रापि प्रसिद्धा अस्ति। मार्गशीर्ष शुक्लषष्ठ्यां यात्रा इयम् अनुष्ठीयते। एवं अग्रे पुष्याभिषेक यात्रापि अस्ति, पौषमासी तत्र अनुष्ठीयते। एवं रूपेण भगवतः विविधाः द्वादशयात्राः अवश्यं प्रसिद्धाः भवन्ति। वयम् अद्य महत् सौभाग्यात् महाप्रभोः श्रीजगन्नाथस्य प्रसिद्धां रथयात्रां दूरदर्शनमाध्यमेन अतीव आनन्देन अतीव उत्साहेन स्पष्टभाषया प्राञ्जलभाषया हिन्दीभाषया आङ्ग्लभाषया संस्कृतभाषया अत्र श्रवणं कृतवन्तः। भाग्यं सौभाग्यमर्जितवन्तः। अहो भाग्यम् अस्माकम्। एतदर्थं पुनरेकवारं भुवनेश्वर दूरदर्शनकेन्द्रस्य सर्वेभ्यः पदाधिकारिभ्यः एवं च भारत सर्वकारस्य सूचना मन्त्रणालयस्य सर्वेभ्यः पदाधिकारिभ्यः ओडिशा सर्वकारस्य जिल्ला प्रशासनस्य सर्वेभ्यः पदाधिकारिभ्यः वयं हार्दं कार्तज्ञं विनिवेदयामः। महाप्रभोः श्रीजगन्नाथस्य चरणकमलतले वयं सविनयं प्रार्थयामः। जगतः मङ्गलं भवतु, जगतः कल्याणं भवतु। पुनः आगामिनि वर्षे रथयात्रा यथा तत्र भक्तयुक्ता रथयात्रा भवतु, सर्वेपि भक्ताः आगच्छन्तु, अस्माकं संसारात् कोरोना रोगः दूरीभूतः भवतु, सर्वे भयमुक्ताः भवन्तु इति अद्य प्रार्थनां कुर्मः। एकः कविः स कविरत्नपुरुषोत्तममिश्रः स नीलाद्रिनाथशतके एवं कथयति तत्र जगन्नाथः भवति पतितपावनः। इयं यात्रा भवति पतितपावनयात्रा। महाप्रभोः श्रीजगन्नाथस्य इयं या रथयात्रा सा भवति पतितपावनयात्रा। अतः पतितजनानां दुःखं ज्ञातुं स निवेदयति। नीलाद्रौ पदवीक्षणेन रहिता पायात् सदा रात्रिकं सा यस्य अधिधूपमीश पुनरावृत्याप्यते गृह्णति राजन्ति ददति च वर्गममला मूर्तिवटेनो मुभृत्। नीलाद्रि पदवीक्षणेन रहिता पायात् सदा रात्रिकं। जयता जगन्नाथः जयता जगन्नाथः जयता जगन्नाथः। एकः कविः इदानीं रथस्य पुरतः उपविश्य कविः तत्र प्रार्थनां करोति। भवन्तः पश्यन्तु अस्माकम् उत्कलेषु इयं यात्रा प्रवर्तते। अतः उत्कलीयः संस्कृतविद्वान् स उत्कलीय छन्दसा उत्कलीय